सुवर्णपद्मनी तटान्तदिव्यधर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदाशिवाय शम्भवे शतुङ्गभङ्गज सुधांसुखण्डमूळये पतङ्गपङ्कजासु हृत्कृपीटयो निचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालि बन्धवे सदा नमः शिवाय ते सदाशिवाय शम्भवे चतुर्मुखान वेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये ताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरा प्रबाळभासमानवक्त्रमण्डलश्रिये रक्तविष्णुपालिने। सदा नमः शिवाय ते सदा शिवाय सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता सहस्रभानुमण्डलप्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरधाय रम्यपत्र वृध्रधाङ्गपाणये प्रसाधरेन्द्र चापसिञ्जिनी स्वसारथीकृता यन्न वेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शम्भवे अति प्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मना गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय मृकण्डुसूनुरक्षणावधूतदण्डपाणयी सुगन्धमण्डलस्फुरत् प्रभाजितामृतांशबे अखण्डभोगसम्पदद्धलोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय शम्भवे नियमाचित शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाथाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने क्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय सुवर्णपद्मनीतटान्तदिव्यहर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शतुङ्गभङ्गजःजा पतङ्गपङ्कजा पतङ्गपङ्कजासुहृत्कृपीटयो निचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालिबन्धवे सदा नमः शिवाय ते सदा शिवाय शम्भवे चतुर्मुखान वेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये चतुर्विदार्धदानशौण्डताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे शरन्निशाकरप्रकाशमन्दहासमञ्जुला धरा प्रबाळभासमानवक्त्रमण्डलश्रिये करस्फुरत्कपालमुक्तरक्तविष्णुपालिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता सहस्रभानुमण्डलप्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे प्रसादरेन्द्र चापसिञ्जिनी कृता नीलासिने स्वसारथीकृता जनुन्न वेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय श्रुतिप्रभीतदक्षयागभोगिनाकसद्मना गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे मृकण्डुसूनुरक्षणा धूतदण्डपाणयी सुगन्धमण्डलस्फुरत् प्रभाजितामृतांशबे लोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय सदा सदाशिवाय शम्भवे मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाधाय महेश्वराय हालाहलाङ्कृतकन्धराय मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने पतये शिवाय नमो नमः सुन्दरताण्डवाय सुवर्णपद्मनीतटान्तदिव्यधर्मवासिने सुवर्णवाहनप्रियाय सूर्यकोटितेजसे अपर्णया विहारिणे पणाधरेन्द्रधारिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे सतुङ्गभङ्गजः सुधां सुधांसुखण्डमूळये पतङ्गपङ्कजा हृत्कृपीटयो निचक्षुषे भुजङ्गराजमण्डलाय पुण्यशालिबन्धवे सदा नमः शिवाय ते सदा शिवाय शम्भवे चतुर्मुखान वेदगीतभूतये चतुर्भुजानुजा शरीरशोभमानमूर्तये चतुर्विदार्थदानशौण्डताण्डवस्वरूपिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे मञ्जुला धरा प्रबाळभासमानवक्त्रमण्डलश्रिये करस्फुरत्कपालमुक्तरक्तविष्णुपालिने सदा नमः शिवाय ते सदा शिवाय शम्भवे सहस्रपुण्डरीकपूजनैकशून्यदर्शना सहस्रनेत्रकल्पितार्य नाच्युताय भक्तिता प्रकाशचक्रदायिने सदा नमः शिवाय ते सदा शिवाय शम्भवे रसरथाय रसाधरेन्द्र कृतानिलासिने स्वसारथीकृता वेदरूपवाजिने सदा नमः शिवाय ते सदा शिवाय शिंभवे अतिप्रगल्भवीरभद्रसिंहनादगर्जिता श्रुतिप्रभीतदक्षयागभोगिनाकसद्मनाम् गतिप्रदाय गर्जिताखिलप्रपञ्चसाक्षिणे सदा नमः शिवाय ते सदा शिवाय शम्भवे मृकण्डुसूनुरक्षणावधूतदण्डपाणये सुगन्धमण्डलस्फुरत्प्रभाजितामृतांशवे प्रभाजितामृतां शे अखण्डभोगसम्पदद्ध लोकभावितात्मने सदा नमः शिवाय ते सदा शिवाय सदा शिवाय मधुरिपुविधिचक्रमुख्यदेवैरपि नियमाचितपापङ्कजाय कनगिरिशराशनाय तुभ्यं रजतसभापतये नमः शिवाय हालास्य नाधाय महेश्वराय हालाहलाङ्कृतकन्धराय मीने मीनेक्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय मीने क्षणाय पतये शिवाय नमो नमः सुन्दरताण्डवाय इति श्रीहालास्य महात्मे पतञ्जलिकृत शिवाष्टकम् सम्पूर्णम्